Harihi Om Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Simple meaning of Dashakam 54, Sloka 7. The Gopas were revived and experienced a profuse showering of bliss in all their limbs and explained, saying, "Oh, what has happened?" Then, seeing you in their front, they realized that this strange bliss was done by you because they had seen your glorious deeds before. தசகம் 54 ஸ்லோகம் 7 எளிய அர்த்தம். கோபர்கள் உயிர்ப்புடன் எழுந்து தங்களின் உடலில் ஒவ்வொரு உறுப்பிலும் பேரானந்தத்தை உணர்ந்தனர். அவர்கள் ஆச்சரியத்துடன், "ஓ, இது என்ன என்ன நடந்தது?" என்று கூறினர். பின்னர் உன்னை முன் காணவும் இந்த விசித்திரமான ஆனந்தம் உன்னுடைய செயலாக இருந்தது என்பதை உணர்ந்தனர். ஏனெனில் உன் மகிமை மிக்க செயல்களை முன்னதாகவே உணர்ந்திருந்தனர். श्रीमन्नारायणीयं दशकं 54 श्लोका 7 किं किं जातः किं किं जातः किं किं जातः हर्षवर्षा अतिरेकः हर्षवर्षा अतिरेकः हर्षवर्षातिरेकः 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 किं किं जातो हर्षवर्षातिरेकः किं किं जातो हर्षवर्षातिरेकः किं किं जातो हर्षवर्षातिरेकः सर्व अङ्गेषु सर्वाङ्गेषु सर्वाङ्गेषु इति उत्थिता इत्युत्थिता सर्वाङ्गेषु इत्युत्थिता सर्वाङ्गेषु इत्युत्थिता सर्वाङ्गेष्वित्युत्थिता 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 गोपसङ्घाः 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 सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वा अग्रे त्वां दृष्ट्वाग्रे त्वां दृष्ट्वाग्रे त्वां दृष्ट्वाग्रे त्वां त्वत्कृतं तत् विदन्तः त्वत्कृतं तत् विदन्तः त्वत्कृतं तत् विदन्तः त्वत्कृतं तद् विदन्तः त्वत्कृतं तद् विदन्तः दृष्ट्वाग्रे त्वां त्वत्कृतं तद् विदन्तः दृष्ट्वाग्रे त्वां त्वत्कृतं तत् विदन्तः दृष्ट्वाग्रे त्वां त्वत्कृतं तद् विदन्तः त्वाम् आलिङ्गन् त्वाम् आलिङ्गन् त्वामालिङ्गन् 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 दृष्टनानाप्रभावाः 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 त्वामालिङ्गन् दृष्टनानाप्रभावाः त्वामालिङ्गन् दृष्टनानाप्रभावाः त्वामालिङ्गन् दृष्टनानाप्रभावाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः
किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः